वज्मन्नुभवेतसेवत्तरन्नधीत्वा अग्ने पित्तमावधे मण्डूकिताभिरागहिते मण्डो यज्ञं पावकवर्णकं शिवं कृते पावकाचितजिं कृपा श्यामश्रुतुषभुषतो न भारुणाः पूर्वन्नया मन्येकशस्यपूर्ण आजो भृणे न तत्सृजानो अजरः अग्ने पावकरोज्या मन्त्रजा देवदिग्वजाः देवान्वक्षिजक्षिजा मनः पावकदी दिवोग्ने देवागुंशावः उपयज्ञगुहविश्चनः अपामिदं निजगुहमुद्रस्य निवेशनम् अन्यन्ते अस्मत्तबन्धु एतयः पावको अस्मद्यगुं दिवो भव देवा देवानां यज्ञिजा यज्ञिजानागुं संवत्सरेणमुपभारमासते अमुदादो हविषो यज्ञे अस्मिन् ध्वजं दुःखमधुनो कुतस्य ये देवा देवेश्वरे वर्तमानन्ते ब्रह्मणपुरयेतारोस्य ये योनत्येव भवते किञ्चन समते सूर्या अधिष्ठुषु प्राणदा अपानदा व्यानदा चक्षुषावक्षोदाः अन्यन्ते अस्मत्तबन्धु हेतजः पावको अस्मभ्यगुं शिवो भव ओम तच्छयोरापदेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्ति नः पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु वेदतं जन्नो स्तुतिपदे चतुष्पदे ॐ शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद अभूमिं विश्वतो हृत्वा अत्र विश्वसदाङ्गुलं यद्भूतं यत्तमन्यं तामृतत्वस्येजानः चन्देनातिरोहसि एतावानस्यो हिमा ततोऽस्याजातिष्ठनिर्णः आदोऽस्य विश्वाभूतानि विपादस्यामृतं दिवे विपादमूर्तौ लयत्पुरुषः आदोऽस्येहा भवात् पुनः अतो विश्वं चक्रामतो आसनानसते अभि तस्मात् विराटजायत विराजो अधिपूरुषः तजातो अत्यरिष्यत पश्चात् भूमिमहो पुनः पुरुषेण हविषा देवाजिन्नवतन्वत सन्तो अस्याद्विराज्यं ग्रीष्मजित्मशरद्धभिः सप्तास्यासन्वरिदजः त्रिसप्तसमिधकृताः देवायज्ञं तन्वानाः अवत्नं पुरुषं वशं संयज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमक्रतः तमेन देवा अजगन्त आद्यार्यजस्तुजे तस्मात् सर्वहुतः संवयं प्रदास्यं